मित्राणि, अधुना अहं धर्मशालानगरे अस्मि। धर्मशाला इति हिमाचलप्रदेशराज्यस्य पर्वतस्थानकम् अस्ति। अहं मम परिवारेण सह धर्मशालानगरम् आगतवती। अस्मिन् समये भाग्यनगरे अधिकम् उष्णतापम् अस्ति। भाग्यनगरस्य उष्णतापात् पलायनार्थम् अहं धर्मशालानगरम् आगतवती। एतत् अस्ति हिमाचलप्रदेशराज्यस्य पर्यटनशाखायाः तौलाधर् नाम वसतिमन्दिरम् अस्ति। अत्र अहं दिनद्वयं निवसामि। अनन्तरं मम प्रकोष्ठमपि अस्मिन् वसतिमन्दिरे दर्शयामि। अत्र लघु उद्यानमपि वसतिमन्दिरस्य पार्श्वे अस्ति। एवं प्रकारेण मम वसतिमन्दिरम् अत्र अस्ति। मम प्रकोष्ठे अलिन्दतः मनोहराणि पर्वतानि अपि द्रष्टुं शक्यते। नमः संस्कृताय, धन्यवादः।